गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। हरि ओम ओम शन्नो देवी रविश्रयः भवन्तु प्रीतये शन्नो रविश्रवन्तु नः। गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। गंगादि सप्ततीर्थेभ्यो नमः। प्रयागराज तीर्थराजाय नमः। भगवती भक्तमकरवाहनाय गंगादेव्यै नमः। हस्तौ प्रक्षाल्य ओम केशवाय नमः। केशवो मां पुनातु। ओम नारायण